आकाशवाण्याः सुविशिष्टस्य संस्कृत साप्ताहिकी कार्यक्रमस्य अभिनवे अंकेऽस्मिन् भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। सहृदयानां मनोविनोदकरं नूतनम् अंकम् आदाय समुपस्थितोऽस्मि अहं दिव्यानन्द झा। वयं जानीमः यत् पृथिव्याम् अनेकानि रत्नानि विद्यन्ते, तेषु सुभाषितम् अन्यतमं रत्नं विद्यते। महाभारतात् एतादृशम् एव एकं रत्नम् आदाय उपस्थितोऽस्ति मम सहयोगी गोविन्दवल्लभः। तर्हि श्रूयन्ताम्। सत्यं वेदास्तथाङ्गानि, सत्यं विद्यास्तथा विधिः, व्रतचर्या तथा सत्यम्। ओंकारः सत्यमेव च। सत्य ही वेद और वेदांग है, सत्य ही विद्या और विधि है, सत्य ही व्रतचर्या है तथा सत्य ही ओंकार है। निश्चयेन सर्वं सत्ये प्रतिष्ठितम्। मित्राणि, सम्प्रति अग्रेसरामः प्रसंग प्रभागं प्रति। अद्य आचार्य सर्वेश त्रिपाठी रचितं काश्मीर वर्णनं प्रस्तौति मम सहयोगिनी लता। नगाधिराज वक्षरत्न रूपचारु भाति ते, सुगोत्तनीलतादिलम्ब माल साल संयुते, समस्त वन्य वैभवस्य चारु चारु सुस्मिते, त्वदीय भूमि गौरवं नमामि काश्यमीरिके, शिवागमस्य दुर्गमे तुशक्ति चक्रचालिका, सुकाव्यतंत्र वीरनाट्य दर्शनादिपालिका, समस्त भारतीय चिन्तनस्य वीज्य साधिके, त्वदीय भूमि गौरवं नमामि काश्यमीरिके, त्वदीय भूमि गौरवम्। अयि अस्माकं जागरूकाः श्रोतारः, इदानीं श्रूयतां साप्ताहिको वैश्विकः वृत्तान्तः साप्ताहिकी वार्ताभागे। अद्य अखिल विश्वस्य साप्ताहिक्यो वार्ताः आदाय उपस्थितो वर्तते अस्मदीयः सहयोगी सुनील जोशी। कनाडायाम् आयोजितम् इन्वेस्ट इंडिया इति सम्मेलनं दृश्यश्रव्य माध्यमेन सम्बोधयता प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना श्रम शिक्षा कृषि चेति क्षेत्र त्रये जातानां परिष्काराणां श्लाघा कृता। तेनोक्तं यत् देशेन सुदृढ परिवर्तनाय वैश्विक महामारी संक्रमण मध्ये संरचनात्मकाः परिष्काराः विहिताः। केन्द्रीय मन्त्री रामविलास पासवानः नवदिल्ल्यां निधनम् उपगतः। असौ चतुःसप्तति वर्षीयः आसीत्। असौ लोकसभायै अष्टवारं प्रचितः आसीत्। प्रशासनेन कोरोना महामारी प्रकरणं निध्याय मनोरञ्जनोद्यानेषु तत्सम्बद्धेषु अन्येषु स्थलेषु च संक्रमणतः सुरक्षायै मानक संचालन प्रक्रिया प्रख्यापिता। बिहार राज्ये विधानसभा निर्वाचनस्य द्वितीय चरणस्य अधिसूचना प्रख्यापिता वर्तते। अनया सह सप्तदश जनपदानां चतुर्नवति निर्वाचन क्षेत्रेषु नामांकन पत्र प्रपूरणस्य प्रक्रिया आरब्धा वर्तते। भारतीय रिजर्व बैंकेन प्रमुख कुसीद परिमितयः यथावस्थमेव प्रवर्तिताः। रिजर्व बैंकेन स्वीय द्वैमासिक मौद्रिक नीतेः घोषणापि कृता। प्रधानमन्त्रिणा भारतीय विदेश सेवा इत्यस्य स्थापना दिवसोपलक्ष्ये सर्वे अधिकारिणः वर्धापिताः। सुधी श्रोतारः, अद्य ज्ञान विज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते संस्कृत संस्कृति सेवकाः, कर्तव्यपरायणाः, सरल हृदयाः, नाना पुरस्कार समलंकृताः, उत्तर प्रदेश संस्कृत संस्थानाध्यक्षाः आचार्य वाचस्पति मिश्रवर्याः। इदानीं भट्टराय युवराज द्वारा साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति
आचार्य मिश्रवर्यस्य विचारान्। डॉक्टर वाचस्पति मिश्रवर्य, संस्कृत साप्ताहिकी कार्यक्रमे भवते हार्दिकं स्वागतं व्याहरामि। धन्यवादाः। आचार्य वर्य, संस्कृत भाषा विकासाय भवता निरन्तरं विभिन्नानि आयोजनानि क्रियन्ते इति सर्वोऽपि जनो जानीते। कथं संस्कृते भवतः ईदृशी रुचिरभवत्? कृपया प्रतिपाद्यताम्। धन्यवादः। संस्कृतं प्रति मम रुचिर् बाल्यकालादेव आसीत्। वेदध्वनिं श्रावं श्रावं, महात्मनाम् उपदेशं श्रावं श्रावं च मम रुचिः संस्कृतभाषां प्रति बलवती जाता। तत एव गुरुकुल प्रभात आश्रमस्य पूज्य गुरुवर्याणां श्रीमतां कुलपति महाभागानां मार्गनिर्देशने संस्कृताय जीवनम् अर्पितं मया। मान्य महोदय, आधुनिक समाजः संस्कृतं प्रति दृढ रुचिः कथं भवितुमर्हति? अस्मिन् विषये भवतः किमपि मतम्? अत्र आंग्ल शासन समये लाडमे काले द्वारा प्रस्तावित शिक्षानीतिरेव संस्कृतं प्रति समाजस्य अरुचिः कारणम्। तया भारतीय जनमानसे भारतं प्रति, भारतीयतां प्रति, भारत सम्बद्ध तत्व जातं प्रति काचित् हीन ग्रन्थि विकसिता। लाडमे काले प्रत्यपादयत् यत् संस्कृते यावत् तथ्यभूतं तत्सर्वम् आंग्लभाषायाः पुस्तकमञ्जूषायाः अर्धकोष्टकतुल्यमपि नास्ति। परं वयं जानीम संस्कृतभाषा न केवलं भारतीयभाषाणामात्मा, अपि तु अस्यां भाषायां पदे पदे ज्ञानविज्ञानतत्त्वानि निहितानि सन्ति। तत्र महद्ग्रन्थानां, संहितानां, शास्त्राणां तु का कथा। तानि तत्त्वानि एव पौनःपुन्येन अस्माभिः समाजे भृशम् उपस्थापनीयानि। तदत्र अस्माकं समेषां संस्कृतानुरागिणां संस्कृतज्ञानां प्रमुखं कर्तव्यं यत् समाजे प्रतिगृहं प्रतिजनम् अस्याः भाषायाः वैज्ञानिकमहत्त्वं प्रापणीयम् अवबोधनीयं च। तेन निश्चप्रचं समाजे संस्कृतं प्रति सुरुचिः पुनश्च वर्धिष्यते तराम्। डॉक्टर वाचस्पतिवर्य, उत्तर प्रदेश संस्कृत संस्थानस्य अध्यक्ष पदं विभूषयतु भवतु महनीयं कार्यं वीक्ष्य यशस्विना मुख्यमंत्रिणा आदित्यनाथ योगिना पुनरपि कार्यकाल एकवर्षस्य कृते अनुमतो भवतः इति तु विदितमेव। भवता त्रिषु वर्षेषु किं किं महत्त्वपूर्णं कार्यं कृतम् इति संक्षेपेण विज्ञाप्यताम्। अस्माभिः विगत त्रिषु वर्षेषु यानि लक्ष्यानि निर्धारितानि तदनुगुणं कार्याणि सम्पादितानि अपि। तत्र इदमेव प्रथमतया सुनिश्चितम् आसीत् यत् अस्याः भाषाया छवि सरस सुबोधा सरला इति भाषारूपेण समाजे प्रथिता स्यात्। तदर्थं 7,000 प्राथमिक शिक्षकाणां संस्कृत वाग्व्यवहार कार्यशाला संस्थानेन सञ्चालिता। अधुना अपि ऑनलाइन माध्यमेन सरल संस्कृत सम्भाषणस्य कृते प्रायः 6,000 जनानां समूहः 20-दिवसात्मकायै कार्यशालायै पञ्जीकरणं कारितवान्। प्रायशः 16% जनाः प्रथमस्तरम् उत्तीर्य द्वितीयस्तरीय कार्यशालायै सज्जिताः सन्ति। भविष्यकाले अपि सम्पूर्णे भारते पञ्जीकरणस्य विस्तारं कृत्वा लक्षशः जना सरल संस्कृत सम्भाषण पद्धतौ अभ्यस्ता भवेयु इति अस्माकम् उद्देश्यम्। संस्कृतं सर्वत्र, संस्कृतं सर्वेषाम् इति धिया संस्थानम् एकत्र भारतीय प्रशासनिक सेवायै, उत्तर प्रदेश प्रादेशिक प्रशासनिक सेवायै निःशुल्कम् अनुशिक्षणं व्यवस्थापयति। अपरत्र उत्तर प्रदेशस्य प्रतिजनपदं कर्मकाण्ड पौरोहित्य प्रशिक्षणं, ज्योतिषवास्तु प्रशिक्षणं, योग प्रशिक्षणं, नाट्याभिनय प्रशिक्षणं अधिकृत्य पृथक् पृथक् कार्यशालाः सञ्चाल्यन्ते। प्रतिजनपदम् अर्हतानुगुणं संस्कृत विद्यालयानां कृते सङ्गणकं, तस्याधारपीठिका, पुस्तकमञ्जूषा प्रदानमपि संस्थानेन कृतम्। संस्कृत छात्रेभ्य छात्रवृत्ति वितरणम् इत्यादय महत्या योजना संस्थानेन संचालिताः वर्तन्ते। मान्य महोदय, सद्यः एव सर्वकारीय प्रेस नोट इति संस्कृत भाषायामपि उत्तर प्रदेशे प्रकाश्यते इति भवतः प्रयासेन दृश्यते।
वयं ज्ञातुम् इच्छामः यत् श्रीमतो योगिनः संस्कृतं प्रति दृष्टिकोणः कीदृशो वर्तते। अयं निर्णयः ऐतिहासिको वर्तते। अनेन सर्वत्र नवीना क्रान्तिरुत्पन्ना अस्ति। स्वतन्त्रे भारते शासनादेशाः राजाज्ञाः संस्कृते निस्सार्यताम् इति अस्माकं लक्ष्यमस्ति। यथा पूर्वै शासकैः शिलालेखा संस्कृते कारिता तथैव सर्वकारः प्रेस विज्ञप्तिं संस्कृतेपि प्रकाशयेत्। माननीय मुख्यमन्त्रिणा आदित्यनाथ योगी महोदयेन औदार्येण भारतीय संस्कृति संस्कृत संवर्धनाय इदं समादिष्टम् इति प्रमोदकरम् अस्ति वृत्तम्। अग्रेपि बहु किमपि करणीयमस्ति। मान्यानां योगी महोदयानां संस्कृतं प्रति दृष्टिकोणः अत्यन्तं श्लाघनीयो अन्यैश्च शासनकर्तृभिः अनुसरणीयं वर्तते। अस्तु, बहु शोभनम्। भवता साक्षात्काराय समयः कल्पितः, तदर्थं भूरि भूरि धन्यवादाः। भवतः कृतेपि बहुशः धन्यवादाः। सुविख्यातानां संस्कृत संस्कृति सेवकानां आचार्य वाचस्पति मिश्र वर्याणां नितरां प्रेरणादायकानि वचनानि श्रुत्वा वयं नूनम् आप्लाविताः जाताः। अयि संस्कृत समाराधकाः, आगच्छन्तु संस्कृत दिग्दर्शनी प्रभागे, यत्र विश्वस्मिन्नपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीय सहयोगी नरेन्द्र दत्त सेमवालः। उत्तराखण्ड संस्कृत अकादम्या महात्मा गांधी जन्म जयन्तीमुपलक्ष्य अक्टूबर द्वितीयायां राष्ट्रियं संस्कृत युव कवि सम्मेलनं समायोजितम्, यत्र समस्त देशात् प्रचितैः दशभिः संस्कृत युव कविभिः निज कविताः संश्राव्य श्रोतृणां चेतांसि समाह्लादितानि। उत्तर प्रदेश संस्कृत संस्थानेन प्राशासनिक सेवायां गन्तुकामानां संस्कृत छात्राणां कृते प्रतियोगी परीक्षायै मार्गदर्शनं प्रदीयते। संस्कृत विषयस्य स्नातक स्नातकोत्तर शोधक छात्राणां कृते छात्रवृत्तिः अपि प्रदास्यते। इलाहाबाद विश्वविद्यालयस्य संस्कृत विभागः पण्डित गंगानाथ झा पीठः चेत्येतयो द्वयो संयुक्त तत्वावधाने अक्टूबर मासस्य एकादश्याम् उपनिषत्सु मानवीय कल्याण भावना इति विषयमाधृत्य राष्ट्रिय बौद्धिक परिसंवादः आयोजयिष्यते। उच्यते यत् प्रकृतिः रक्षति रक्षिता इति। अद्य पर्यावरणं प्रति जागरूकता सन्देशं प्रसारयत् एकं बालगीतं प्रस्तूयते बाल मनोवल्लरी प्रभागे। अहो, सुमधुरं बालगीतं श्रुतं अस्माभिः। मान्याः श्रोतारः,
अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिन्दी गुजराती भाषा संगमम्। प्रथमं वाक्यमस्ति, भारत देशः उत्सव प्रियो देशः अस्ति। पहला वाक्य है, भारत उत्सव प्रिय देश है। गुजराती में भारत पर्व प्रिय देश छे। द्वितीयं वाक्यमस्ति, अत्र धार्मिकोत्सवाः सांस्कृतिकोत्सवाः राष्ट्रियोत्सवाः च परिपाल्यन्ते। दूसरा वाक्य है, यहाँ अनेक धार्मिक सांस्कृतिक और राष्ट्रीय उत्सव मनाए जाते हैं। गुजराती में अहिया अटेले के भारत मां केटलाए धार्मिक सांस्कृतिक अने राष्ट्रीय पर्व मनावा मां आवे छे। तृतीयं वाक्यमस्ति, स्वतंत्रता दिवस गणतंत्र दिवस गांधी जयंती च अस्माकं राष्ट्रियोत्सवाः सन्ति। तीसरा वाक्य है, स्वतंत्रता दिवस गणतंत्र दिवस तथा गांधी जयंती हमारे राष्ट्रीय उत्सव हैं। गुजराती में स्वतंत्रता दिवस गणतंत्र दिवस अने गांधी जयंती अमारा राष्ट्रीय पर्व छे। चतुर्थम वाक्यमस्ति, गांधी जयंती अक्टूबर मासस्य द्वितीय दिनांके आमान्यते। चौथा वाक्य है, गांधी जयंती 2 अक्टूबर को मनाई जाती है। गुजराती में गांधी जयंती 2 अक्टूबर ना रोज मनावा मा आवे छे। पंचमम वाक्यमस्ति, अस्मिन् दिने महात्मा गांधी ने श्रद्धांजलि ही समर्प्यते। पांचवा वाक्य है, इस दिन महात्मा गांधी जी को श्रद्धांजलि समर्पित की जाती है। गुजराती में आ दिवसे पूज महात्मा गांधी जी ने श्रद्धांजलि आपवामा आवे छे। मित्राणि, इदानीं आन्वीक्षिकी इत्याख्ये प्रभागे अक्टूबर मासे अस्मिन् सप्ताहे घटितानाम् इतिहासगतानाम् घटनानाम् उल्लेखो विधीयते। अक्टूबर मासस्य षष्ठे दिनांके प्रख्यातस्य भारतीय खगोल विज्ञानिनः मेघनाद साहा वर्यस्य जन्मदिवसः अवर्तत। मासेऽस्मिन् सप्तमे दिनांके श्रेष्ठ क्रान्तिकारिण्याः दुर्गाभाभीत्यस्याः सुप्रसिद्धायाः गजल गायिकायाः बेगम अख्तरस्य च जन्मदिवसः आसीत्। अपि च अस्यैव मासस्य अष्टमे दिनांके सुविख्यात नेतुः लोकनायक जयप्रकाश नारायणस्य पुण्यतिथिः परिपाल्यते। अयि प्रियाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तन वेला सम्प्रति समापन्नास्ति। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वीयोद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल संकेतोऽस्ति संस्कृतसाप्ताहिकी sanskritsaapaahikee@gmail.com इति। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अंकम् आदाय पुनः उपस्थास्यामहे। भवेत्तावत् मंगलम्।